द्वितीयः सर्गः सरस्वती प्रसादः। नारदस्य तु तद्वाक्यं श्रुत्वा वाक्यविशारदः पूजयामास धर्मात्मा सह शिष्यो महामुनिः। यथावत् पूजितस्तेन देवर्षिर्नारदस्तदा आपृष्ट्वैवाभ्यनुज्ञातः स जगाम विहायसं समुहूर्तं गते तस्मिन् देवलोकं मुनिस्तदा जगाम तमसा तीरं जाह्नव्यास्त्वविदूरतः स तु तीरं समासाद्य तमसा यामुनिस्तदा शिष्यमाह स्थितं पार्श्वे दृष्ट्वा तीर्थमकर्दमम् अकर्दममिदं तीर्थं भरद्वाजनिशामया रमणीयं प्रसन्नाम्बो सन्मनुष्यमनो यथा न्यस्यतां कलशस्ताता दीयतां वल्कलं मम इदमेवावगाहिष्ये तमसा तीर्थमुत्तमम् एवमुक्तो भरद्वाजो वाल्मीकेन महात्मना प्रायच्छत मुनेस्तस्य वल्कलं नियतो गुरोः स शिष्यहस्तादादाय वल्कलं नियतेन्द्रियः विचचारः पश्यंस्तत् सर्वतो विपुलं वनं तस्याभ्यासेतु मिथुनं चरन्तमनपायिनं तदर्श भगवांस्तत्र क्रौञ्चयोश्चारुणिस्वनं तस्मात्तु मिथुनादेकं पुमां सम्पापनिश्चयः जघानवैरनिलयो निषादस्तस्य पश्यतः तं शोणितपरीताङ्गं वेष्टमानं महीतले भार्या तु निहतं दृष्ट्वा रुराव करुणाङ्गिरं वियुक्तापतिना तेन द्विजेन सहचारिणा तामरशीर्षेण मत्तेन पत्रिणा सहितेन वै तथा तु तं द्विजं दृष्ट्वा निषादेन निपातितं ऋषेर्धर्मात्मनस्तस्य कारुण्यं समपद्यत ततः करुणवेदित्वा दधर्मोऽयमिति द्विजः निशाम्य रुदतीं क्रौञ्चीमिदं वचनमब्रवीत् मा निषादप्रतिष्ठान् त्वं मगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधि काममोहितं तस्यैवं ब्रूततश्चिन्ता बभूव हृदि वीक्षितः शोकार्तेनास्य शकुनेः किमिदं व्याहृतं मया चिन्तयन् स महाप्राज्ञश्चकारमतिमान्मतिं शिष्यं चैवाब्रवीद्वाक्यमिदं स मुनिपुङ्गवः पादबद्धोऽक्षरसमस्तन्त्रीलयसमन्वितः शोकार्तस्य प्रवृत्तो मे श्लोको भवतु नान्यथा शिष्यस्तो तस्य ब्रुवतो मुनेर्वाक्यमनुत्तमं परितिजग्राह संमृष्टस्तस्य दुष्टो भवद्गुरोः स्वाभिषेकं ततः कृत्वा तीर्थे तस्मिन् यथाविधि तमेव चिन्तयन्नर्थमुपावर्तत वै मुनिः भरद्वाजस्ततः शिष्यो विनीतः श्रुतवान् मुनेः कलशं पूर्णमादाय पृष्ठतोऽनुजगामः स प्रविश्याश्रमपदं शिष्येण स धर्मवित् उपविष्टः कथाश्चान्याश्चकारध्यानमास्थितः आजगाम ततो ब्रह्मा लोककर्ता स्वयं प्रभुः चतुर्मुखो महातेजा द्रष्टुं तं मुनिपुङ्गवं वाल्मीकिरथ तं दृष्ट्वा सहसोत्थाय वाग्यतः प्राञ्जलिः प्रयुतो भूत्वा तस्थौ परमविस्मितः पूजयामास तं देवं पाद्यार्घ्यासनवन्दनैः प्रणम्य विधिवच्चैनं पृष्ट्वा नामयमव्ययम् अथोपविश्य भगवानासने परमार्चिते वाल्मीकये महर्षये सन्धिदेशासनं ततः ब्रह्मणा समनुज्ञातस्सोऽप्युपाविशदासने उपविष्टे तदा तस्मिन् साक्षाल्लोकपितामहे तद्गतेनैव मनसा वाल्मीकिर्ध्यानमास्थितः पापात्मना कृतं कष्टं वैरग्रहणबुद्धिना यस्तादृशं चारुरवं क्रौञ्चं हन्यादकारणात् शोचन्नेव मोहक्रौञ्चीमुपश्लोकमिमं पुनः जगावन्तर्गतमना भूत्वा शोकपरायणः तमुवाच ततो ब्रह्मा प्रहसन्मुनिपुङ्गवं श्लोक एव त्वया बद्धो नात्र कार्त्या विचारणा मच्छन्दा देवते ब्रह्मणः प्रवृत्तेयं सरस्वती रामस्य चरितं कृत्स्नं कुरु त्वं ऋषिसत्तमा धर्मात्मनो गुणवतो लोको रामस्य धीमतः वृत्तं कथय धीरस्य यथा ते नारदाच्छ्रुतं रहस्यञ्च प्रकाशञ्च यद्वृतं तस्य धीमतः रामस्य सह सौमित्रे राक्षसानां च सर्वशः वैदेह्याश्चैव यद्वृत्तं प्रकाशं यदि वा रहः तच्चाप्यविदितं सर्वं विदितं ते भविष्यति न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां
यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणकथा लोकेषु प्रचरिष्यति यावद् रामायणकथा त्वत्कथा प्रचरिष्यति तावदूर्ध्वमधश्च त्वं मल्लोकेषु निवत्स्यसि इत्युक्त्वा भगवान् ब्रह्मा तत्रैवान्तरधीयत ततः स शिष्यो वाल्मीकिर्मुनिर्विस्मयमाययौ तस्य शिष्याश्च तत्सर्वे जगुः श्लोकमिमं पुनः मुहुर्मुहुः प्रीयमाणाः प्राहुश्च भृशविस्मिताः समाक्षरैश्च्युतिभिर्यः पादैर्गीतो महर्षिणा सोऽनुव्याहरणाद्भूयः शोकः श्लोकत्वमागतः तस्य बुद्धिर्यञ्जाता वाल्मीकिर्भावितात्मनः कृत्स्नं रामायणं काव्यमीदृशैः करवाण्यहम् उदारवृत्तार्थपदैर्मनोरमैस्ततः स रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारधीर्मुनिः तदुपगतसमाससन्धियोगं सममधुरोपनतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरश्च वधं निशामयध्वम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये श्रीमद्बालकाण्डे सरस्वतीप्रसादो नाम द्वितीयः सर्गः।